तनो बौष्पं मौर्वी मधुकरमयी पञ्चविसिकाः वसन्तः सामन्तो मलयमरुतायो तनरदः तदाप्येकः सर्वं हिमगिरिसुदे कामविकृपाम् अबाङ्काते लब्ध्वा जगदितमनङ्को विजयते क्वनत् काञ्जीतामा करिकलभकुम्भस्तननता परीक्षीणामध्ये परिणदशरच्चन्द्रवदना तनोर्बाणान् पासं शृणिमभितदानाकरतलैः पुरस्तादास्तां नः पुरमदितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविडपि वाडि परिवृदे मणिद्वीपे नीभो भवनवदि चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलया भजन्ति त्वां तन्याः कदिसनचितानन्दलहरीं महीमूलाधारे कमभिमणिपूरे हुदवहं स्थितं स्वादिष्ठाने हृदि मरुदमाकाशमुपरि मनोभिभ्रूमध्ये सकलमभिभित्त्वा कुलपदं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरभिरसां नायमहसः अवाप्य स्वां भूमिं भुजगनिभम् अद्युष्टवलयं स्वमात्मानं कृत्वा स्वभिषिकुलकुण्डे कुहरिणी